ह्रीं वशी वशितनं पनं दिनं दिनम् ॐ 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 ह्रीं वशी वशितनं पनं दिनं दिनम् ॐ
ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं पनं दिनं दिनम् ॐ ह्रीं वशीवशीतनं
शीतनं पनं दिनं दिनम् ॐ ह्रीं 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 शीतनं पनं दिनं दिनम्